श्रीमातङ्गी हृदयम्। एकदा कौतुकाविष्टा भैरवं भूतसेवितं भैरवी परिपप्रच्छ सर्वभूतहिते रता। श्रीभैरवी उवाच भगवन् सर्वधर्मज्ञ भूतवात्सल्यभावन अहं तु वेत्तुमिच्छामि सर्वभूतोपकारकं केन मन्त्रेण जप्तेन स्तोत्रेण पठितेन च सर्वथा श्रेयसां प्राप्तिर्भूतानां भूतिमिच्छताम्। श्रीभैरवोवाच शृणु देवी तव स्नेहात् प्रायो गोप्यमपि प्रिये कथयिष्यामि तत्सर्वं सुखसम्पत्करं शुभं पठतां शृण्वतां नित्यं सर्वसम्पत्तिदायकं विद्यैश्वर्यसुखावाप्ति मङ्गलप्रदमुत्तमं मातङ्गां हृदयं स्तोत्रं दुःखदारिद्र्यभञ्जनं मङ्गलं मङ्गलानां च हस्ति सर्वसुखप्रदम्। अस्य श्रीमातङ्गी हृदयस्तोत्रमन्त्रस्य दक्षिणामूर्ति ऋषिः विराट् छन्दः। मातङ्गी देवतां ह्रीं बीजं हूं शक्तिं क्लीं कीलकं सर्ववाञ्छितार्थसिद्ध्यर्थे पाठे विनियोगः। ऋष्यादिन्यासः ॐ दक्षिणमूर्तिर्ऋषये नमः शिरसि विराट् छन्दसे नमो मुखे मातङ्गी देवतायै नमः हृदि ह्रीं बीजाय नमः गुह्ये हूं शक्तये नमः पादयोः क्लीं कीलकाय नमो नाभौ विनियोगाय नमः सर्वाङ्गे। करन्यासः ॐ ह्रीं अङ्गुष्ठाभ्यां नमः ॐ क्लीं तर्जनीभ्यां नमः ॐ हूं मध्यमाभ्यां नमः ॐ ह्रीं अनामिकाभ्यां नमः ॐ क्लीं कनिष्ठिकाभ्यां नमः ॐ हूं करतलकरपृष्ठाभ्यां नमः। अङ्गन्यासः ॐ ह्रीं हृदयाय नमः ॐ क्लीं शिरसे स्वाहा ॐ हूं शिखायै वषट् ॐ ह्रीं नेत्रत्रयाय वौषट् ॐ क्लीं कवचाय हुं ॐ हूं अस्राय फट् ध्यानं। श्यामां शुभ्रां शुबालां त्रिकमलनयनां रत्नसिंहासनस्थां भक्ताभीष्टप्रदात्रीं सुरनिकरकरा सेव्यकञ्चाग्र्युग्मां नीलाम्बोजां शुकान्ति निशिचरनिकरारण्य दावाग्रिरूपां मातङ्गी मा वहन्ती मविमतफलदां मोदिनीं चिन्तयामि। नमस्ते मातङ्ग्यो मृदुमृदि ततन्वै तनुमतां परश्रेयोदायै कमलचरणध्यानमनसं सदा संसेव्यायै सदसि विभुर्दैर्दिव्यादिशनैर्दयार्द्रायै देव्यै दुरितदलनोदण्डमानसे परमातस्ते योजपति मनुमव्यग्रहृदयः कवित्वं कल्पानां कलयति सुकल्पः प्रतिपदम् अपि प्रायो रम्यामृतमयपदा तस्य ललिता नटीमन्या वाणी नटति रसनायां च फलिता तव ध्यायन्तो ये वपुरनुजपन्ति प्रवलितं सदा मन्त्रं मातर्नहि भवति तेषां परिभवः। कदम्बानां मालाः शिरसि युज्यन्ति सदये भवन्ति प्रायस्ते युवतिजनयूतस्ववशगाः सरोजैः सहस्रैः सरसिज पदद्वन्द्वमपि ये सहस्रं नामोक्त्वा तदपि तव डेन्तं मनुमितं पृथङ्नाम्ना तेनायुतकलितमर्चन्ति खलु ते सदा देवव्रात प्रणमितपदाम्बोजयुगलाः तव प्रीते मातर्ददति बलिमादाय बलिना समस्त्यं मांसं वा सुरुचिरसितं राजरुचितं सुपन्याये स्वान्तस्तव चरणमोदैकरसिका अहो भाग्यं तेषां त्रिभुवनमलं भक्ष्यमखिलं लसत्लोलश्रोत्राभरणकिरणक्रान्तिकलितं मितस्मे रज्जोस्रा प्रतिफलितबार्विविर्करितं मुखाम्बोजं मातस्तव पटिलुटत् भ्रूममधुकरं रमाये ध्यायन्ति तजति नहि तेषां सुभवनं परः श्रीमातङ्गा जपति हृदयाख्याः सुमनसा मयं सेव्यः सद्योऽभिमतफलदक्षान्ति ललितः नराये शृण्वन्ति स्तवमपि पठन्ति मम निशं न तेषां दुष्प्राप्यं जगति यदलभ्यं दिविशदां धनात्ते धनमाप्नोति दारार्ति सुन्दरीं प्रियां सुतार्ति लभते पुत्रं स्तवस्यास्य प्रकीर्तनात् विद्यार्थे लभते विद्यां विविधां विभवप्रदां जयार्थे पठनादस्य जयं प्राप्नोति निश्चितं
नष्टराज्यो लभेद्राज्यं सर्वसम्पत् समाश्रितं कुबेरसमसम्पत्तिः स भवेत् द्रुतयं भटन् किमत्र बहुनोक्तेन यद्यदिच्छति मानवः मातङ्गी हृदयस्तोत्र पाठात् तत्स सर्वमाप्नुयात् इति श्रीदक्षिणामूर्तिसंहितायां श्रीमातङ्गी हृदयस्तोत्रम्।